नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो सौवपावपणाशिनो मंगलानं च सौवेसिं परमं हवै मंगलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पंचनमुक्कारो
सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यायाणं नमो उवज्यायानं नमो लोये सौवसाहुनं ऐसो पञ्चनमुक्कारो सर्वपावपणाशिनो मङ्गलानं च सौवेसिं परमं हवै मङ्गलं